ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् अमृतचरिता ज्योतिर्नाथम् अमृतचरिता ज्योतिर्नाथम् आश्रितरक्षक सद्गुरुदेवं ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् प्रेमस्वरूपं ज्योतिर्नाथं ज्ञानप्रदाता ज्योतिर्नाथम् आतुलरक्षक ज्योतिर्नाथम् आतुलरक्षक ज्योतिर्नाथम् अमरपुरीश्वर सद्गुरुदेवं ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् अमृतचरिता ज्योतिर्नाथम् अमृतचरिता ज्योतिर्नाथम् आश्रितरक्षक सद्गुरुदेवम् ज्योतिर्नाथं विश्वान्तर्यामि ज्योतिर्नाथं विभूतिदाता ज्योतिर्नाथं विश्वान्तर्यामि ज्योतिर्नाथं ब्रह्माण्डनायक ज्योतिर्नाथं भक्तमन्दारा सद्गुरुदेवं ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् श्रितजनपोषक ज्योतिर्नाथं प्राणप्रदाता ज्योतिर्नाथं श्रितजनपोषक ज्योतिर्नाथं प्राणप्रदाता ज्योतिर्नाथं रक्षणप्रभुवा ज्योतिर्नाथं रक्षणप्रभुवा ज्योतिर्नाथं तत्प्रणमामि सद्गुरुदेवं ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् अमृतचरिता ज्योतिर्नाथम् अमृतचरिता ज्योतिर्नाथम् आश्रितरक्षक सद्गुरुदेवं ब्रह्मस्वरूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम् ईश्वररूपं ज्योतिर्नाथम्। ధన్యవాదాలు. థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం ఈ విశ్వశాంతి వర్ధిల్లాలి ఛానల్ను సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ను క్లిక్ చేయండి.
రండి విశ్వశాంతికై మాతో చేతులు కలపండి. జై జ్యోతి జగజ్యోతి.